श्रीशारदास्तुतिः अयि चतुरानवक्त्रसरोरुह का नवासिनि हंसरुचे अयि शरदभ्रसुधाकरकान्ति सहस्रसमुच्चय गात्रवरे श्रुतिरससिक्तधरामलते धरामलते पवनाहत वल्लरि नादर जय जय हे गगनाङ्गणचारिणि चन्द्र कला मणिमाल्यधरे शशिखर सिन्धुसमुत्थित वस्त्रधरे स्फटिकशिलामणि निर्मित कङ्कण जय जय हे गगनाङ्गणचरिणि मानसभावविकार हरे स्वरलयतालसमञ्चितगीतपदावलि गुम्फितकाव्यकलि विधिचरणाम्बुरुह भ्रमरि श्रुतिमन्त्र विगुञ्जित कण्ठविले जनगणमानसभावविबोधिनि शुद्धविचार विकास करे जय जय हे गगनागणचारिणि मानस भावविकारनिवदनेत्रगुणे सरसे बहुरितिनिबन्धित गात्रवरे समुचितभावसमुल्लसि देव पदभक् कृमभावलसन्नयने नवनवभावसमुच्छलिताभरण्युतिदीपितकान्तिलते जय जय हे गगनाङ्गणचरिणि मानस अयि बुध काव्यसुमाञ्जलि सत्फलदे हृदय हर देवि विशुद्धसुधां शुकले विविध विधार्थ विकास कर दयात्म विलास धरे कवि जय जय हे गगनांगणचारीणी मानस भाव विकार ऐ व रटेश्वर गामिनि मानि शब्द समुच्चय शस्त्रधरे निज मधुराधर हास विकासमिषादनखामल कान्तिधरे कविरसनग्रतलस्थित सद्गुण गौरव मानधरे जय जय हे गगना गणचरिणि मानस्वभावविकार रे विकास करे कुमतिनिवारिणि सम्मतिकारिणि सज्जनता कुलमानधरे कलुषविदारिणि पुण्यवनावनि सत्कृति कुञ्जल सल्लतिके जय जय हे गगनाङ्गणचारिणि मानस भावविकार अभिमतदायिनि नवरसपायिनि सन्मतिदायिनि शुद्धविभे विभे रतिपतिमि त्रविलासवने वने मलया चलवात समुलसि ते आयि मयि विनियोजय वृत्तिविधायिनि वर्णरते जय जय हे गगनाङ्गणचारिणि मानस भाव विकार रे जय जय हे गगना चारिणी मानस भाव विकार रे जय जय हे गगना चारिणी मानस भाव विकार रे मान स्वभावविकार हरे